रापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां नत्वा सरस्वतीं देवीं शुद्धां पुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् ॐ शान्तिः शान्तिः शान्तिः। दानश्च साच्येत् चतुर्थ्यर्थे इत्यस्य सूत्रस्य विचारं वयं कृतवन्तः। समुपसर्गपूर्वकात् तृतीयान्तेन युक्तात् दान धातोः आत्मनेपदं स्यात्। येन तृतीयान्तेन युक्तः दान धातुः तत्तृतीयान्तं कीदृशं स्यात्? सा या तृतीया, तृतीयान्ते या तृतीया वर्तते सा यदि चतुर्थी विभक्ते अर्थे भवेत् चेत्, तृतीया चतुर्थी विभक्तेः अर्थे भवेत् चेत्, तृतीया चतुर्थी विभक्तेः अर्थे कदा भवति? यदा अशिष्ट व्यवहारः यदि गम्यमानः वर्तते तदा दान धातोः प्रयोगे चतुर्थी विभक्तेः अर्थे तृतीया विभक्तिर्भवति। तादृशेन तृतीयान्तेन युक्तः यः दान धातुः समुपसर्गपूर्वकश्च यः दान धातुः तस्मात् दान धातोः आत्मनेपदं स्यात्। दान धातोः यस्य स्थाने यच्च आदेशः भवति दान तत्र वर्तते यच्छति बालकाय मोदकं यच्छति ब्राह्मणेभ्यः दक्षिणां यच्छति सः यः दान धातुः तस्मात् आत्मनेपदम् अनेन सूत्रेण विधीयते। अग्रिमं सूत्रं सन् प्रत्ययः यदि धातुः क्रियते, सन् प्रत्ययः कस्मात् धातुः भवति? सर्वेभ्यः धातुभ्यः सन् प्रत्ययः भवति। केन सूत्रेण सन् प्रत्ययः विधीयते? धातोः कर्मणः समानकर्तृकादि इच्छायां वा। ईश धातोः कर्मीभूत यः धातुर्वर्तते, ईश धातुना सह एककर्तृकः यः धातुर्वर्तते तस्मात् धातोः इच्छार्थे सन् प्रत्ययः भवति। किन्तु सन् प्रत्ययान्तात् धातोः परस्मैपदं कर्तव्यम् आत्मनेपदं वा इति शङ्का जायते। यथा अणिच् प्रत्ययः यदा क्रियते हेतुमति च सूत्रेण सर्वेभ्यः धातुभ्यः भवति। अणिच् प्रत्यये कृते सति धातोः परस्मैपदमपि भवति आत्मनेपदमपि भवति। अणिचश्च इति सूत्रेण आत्मनेपदं परस्मैपदमपि। तथैव सन् प्रत्ययान्तात् धातोः उभयपदं भवति वा परस्मैपदम् आत्मनेपदम् एव वा भवति इति शङ्का जायते। शङ्का ज्ञाता। यथा गम धातोः वयं सन् प्रत्ययं योजितवन्तः। गम धातोः सन् प्रत्यये कृते सति किं भवति तस्य रूपं? गम्यते जिगमिषति इति रूपं भवति। गम गम जगम। तदनन्तरं सन्यतः सूत्रेण अभ्यासस्य अकारस्य स्थाने इकारादेशः भवति। तदनन्तरं धातुः तु अनिट् वर्तते, ततोपि सन् प्रत्यये परे सति गम धातोः इडागमः भवति। किं तत्र गमेरिट् परस्मैपदेषु सकारादौ प्रत्यये परे सति गम धातोः इडागमः भवति। सन् प्रत्ययस्य सकारस्य आदेशप्रत्ययोः सूत्रेण षत्वं भवति। जिगमिष इति धातुर्वर्तते, जिगमिष। अस्मात् धातोः परस्मैपदं कर्तव्यम् आत्मनेपदं वा इति निर्णयः कथं भवति? अयं धातु गम धातुः नास्ति सम्प्रति। जिगमिष अयम् अपरः धातुर्वर्तते। गम धातोः धातुसंज्ञा भुवादयो धातवः सूत्रेण भवति। जिगमिष इत्यस्य धातुसंज्ञा सनाद्यन्ता धातवः इति सूत्रेण भवति। अतः धातुः भिन्नः वर्तते। गम प्रकृतिक जिगमिष धातुर्वर्तते। गम धातु भिन्नः, अयं धातु भिन्नः। गम धातु परस्मैपदी आसीत्, गच्छति गम धातुः परस्मैपदी। किन्तु जिगमिष अयं धातु परस्मैपदी आत्मनेपदी वा
अस्य निर्णयः कथं? तर्हि अनेन सूत्रेण उच्यते यदि सन् प्रत्ययात् पूर्वः यः धातुः परस्मैपदी तदा सन् प्रत्ययान्तात् तस्मात् धातोः परस्मैपदमेव भवति। सन् प्रत्ययस्य प्रकृतिः यदि परस्मैपदी तर्हि सन् प्रत्ययान्तात् परस्मैपदम्। सन् प्रत्ययस्य प्रकृतिः यदि आत्मनेपदी तदा सन्नन्तात् अपि आत्मनेपदं भवति। एतादृशम् एकं सूत्रं पूर्वमपि गतम्। आम् प्रत्ययोत्क्रियोऽनुप्रयोगस्य आम् प्रत्ययस्य प्रकृतिः यदि परस्मैपदी वर्तते तर्हि अनुप्रयुज्यमानः यः क्री धातुर्वर्तते यस्य अनुप्रयोगः क्रियते। यथा गोपायन् चकार, कामयान् चक्रे। तत्र अनुप्रयुज्यमानात् क्री धातोः परस्मैपदं कर्तव्यम् आत्मनेपदं वा उभयपदं वा इति शङ्कायां तत्र समाधानं वर्तते। आम् प्रत्ययस्य प्रकृतिः यदि परस्मैपदी तर्हि अनुप्रयुज्यमानात् क्री धातोः परस्मैपदमेव भवति। यथा गोपायान् चकार, तत्र गोपायान् चक्रे इति न कर्तव्यम्। तथैव यदि आम् प्रत्ययस्य प्रकृतिः आत्मनेपदी यथा कामयान् चक्रे, एधयान् एधामास, तथैव किं भवति एधान् चक्रे, तत्रापि भवति एधान् चक्रे। आम् प्रत्ययस्य प्रकृतिः आत्मनेपदी तर्हि अनुप्रयुज्यमानात् क्री धातोः आत्मनेपदं भवति। यथा तथैव अत्रापि सन् प्रत्ययात् पूर्वः यः धातुः परस्मैपदी वर्तते तस्मात् धातोः सन् प्रत्यये कृते सति आत्मनेपदमेव भवति। यदि धातुः पूर्वं परस्मैपदी तर्हि सन्नन्तात् परस्मैपदम्। यदि धातुः पूर्वम् आत्मनेपदी तर्हि धातोः सन्नन्तात् आत्मनेपदम् इति सूत्रम् अत्र विधानं करोति। पूर्ववत् सनः, पूर्ववत् इति अव्ययं वर्तते। सनः इति पञ्चविभक्तेः एकवचनं। पूर्ववत् अतिदेशसूत्रं वर्तते। तत् वद्घटितत्वम् अतिदेशत्वम्। सनः पूर्वः यः धातुः तेन तुल्यं सन्नन्तात् अपि आत्मनेपदं स्यात्। वस्तुदृष्ट्या एतत् सूत्रम् आत्मनेपदविधायकम्। सन् प्रत्यय सनः पूर्वः, सनः सन् प्रत्ययात् पूर्वः यः धातुः यथा वर्तते परस्मैपदी वर्तते आत्मनेपदीर्वा वर्तते तेन तुल्यं सन्नन्तात् अपि आत्मनेपदम्। सन् प्रत्ययात् पूर्वः धातुः आत्मनेपदी तर्हि तथैव सन् प्रत्ययान्तात् अपि आत्मनेपदम् एव स्यात् इति सूत्रेण आत्मनेपदं विधीयते। सूत्रस्य अर्थं ज्ञातवन्तः न वा भवन्तः सर्वे? किं सन् प्रत्ययः यदा क्रियते अस्माभिः तस्मात् पूर्वं यदि धातुः परस्मैपदी तर्हि तेन तुल्यः तेन सदृशः सन् प्रत्ययान्तात् अपि किं भवति? आत्मनेपदमेव भवति। यदि मूलधातुः आत्मनेपदी तर्हि सन् प्रत्यय प्रयुक्ते सत्यपि सन्नन्तात् आत्मनेपदमेव भवति। ज्ञातं? यथा उदाहरणं पश्यन्तु। एध वृद्धौ धातुर्वर्तते। अयं धातुः आत्मनेपदी परस्मैपदी वा? आत्मनेपदी। आत्मनेपदी नाम धातूनाम् अयं प्रतिनिधिः वर्तते। भुवादि गणे परस्मैपदम् आत्मनेपदम् उभयपदम् इति पदत्रयं तु भवत्येव धातुषु। भुवादि गणे यावन्तः परस्मैपदी धातुनः तेषां नायकः कः धातुर्वर्तते? परस्मैपदी धातूनां नायकः भूधातुर्वर्तते। आत्मनेपदी धातूनां नायकः एदवृद्धौ धातुः वर्तते। वस्तुदृष्ट्या भूधातु तु उभयेषां परस्मैपदी आत्मनेपदी नाम धातूनां नायकः भुवादिगण इति तत्र उच्यते। ततोपि भूधातुः परस्मैपदी वर्तते स्वयं, अतः सः परस्मैपदी धातूनां प्रतिनिधिः नायकः वर्तते। एदवृद्धौ धातुः आत्मनेपदी धातूनां प्रतिनिधिः प्रधानः वर्तते। तस्यैव प्रथमः विचारः भुवादिगणे कृतः। धातुर्वर्तते एध
अस्मात् धातोः सन् प्रत्यये कृते सति एध सन् प्रत्ययस्य स, तदनन्तरं किं भवति? एध धातुः सेट् अस्ति अनिट् वा? सेट् वर्तते। कृद क्षुद बुद्ध बन्ध युध रुध राध व्यध साध शुद सिद्ध्या धान्तकारिकायाम् एकादश धातवः अनिट् धातवः सन्ति, तेषु अयं धातुः न वर्तते। अतः अस्मात् धातोः सन् प्रत्यये कृते सति सन् प्रत्यये वलादिः वर्तते, आर् धातुकः वर्तते, अतः अस्य इडागमः भवति। सन् प्रत्ययस्य इडागमः भवति। इडागमे सति एद् ईश एद् ईश। सन् प्रत्ययस्य सकारस्य स्थाने आदेश प्रत्यययोः सूत्रेण षत्वं भवति। एधिष कः धातुः इदानीं वर्तते? एधिष। तदनन्तरम् अत्र संयङ्गोः इति सूत्रेण द्वित्वं कर्तव्यम्। सन्नन्तस्य धातोः यङन्तस्य वा धातोः अनभ्यास धातोः यः प्रथम एकाच वर्तते तस्य द्वित्वं भवति। किन्तु यदि धातुः अजादिर्वर्तते तर्हि द्वितीयस्य एकाचः द्वित्वं भवति। ज्ञायते? अजादिर्द्वितीयस्य एकाचो द्वे प्रथमस्य अजादिर्द्वितीयस्य। धातुः यदि अजादिः तर्हि द्वितीय एकाच द्वित्वं भवति। पश्यन्तु अत्र धातुः कः वर्तते? एधिष अयं धातुः। अयं धातुः अनेकाच वर्तते। तथा च अजादिः धातुः अयम्। एधिष अयं धातुः अजादिर्वर्तते। अतः किं कर्तव्यं? प्रथम एकाच द्वित्वं द्वितीय एकाच वा? द्वितीय एकाच द्वित्वं भवति। द्वितीय एकाच कः वर्तते अत्र? एकाच वर्तते वा? तत्र समुदायः ग्रहणीयः। पूर्वमुक्तवान् वृक्षचालनन्यायेन एका शाखा यदि वानरेण चाल्यते, वानरः एकां शाखां सञ्चालयति, दोलयति, तदा वयं किं वदामः? वृक्षः चलति। न ज्ञायते? एकस्मिन् अवयवे यदि क्रिया भवति तदा सा क्रिया केवलं तत्रैव जाता इति न, अपितु सम्पूर्ण अवयविनी सा क्रिया जाता इति उच्यते। ग्रामः दग्धः, एकं गृहं दग्धं, किन्तु जनाः किं वदन्ति? सर्वः ग्रामः दग्धः इति। तथैव अत्रापि एकाच् इति शब्देन केवलम् अच् स्वरूपः न ग्रहणीयः, व्यञ्जनेन सह अचः ग्रहणं भवति। वारं वारम् अस्य विचारं वयं कृतवन्तः। भुव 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 तत्र समुदायस्य द्वित्वं जातं, न तु केवलम् उकारस्य द्वित्वं। तथैव अत्रापि द्वित्वं भवति। धिष् कस्य द्वित्वं भवति? धिष्। एकारं स्थापयतु भिन्नं, यत् द्वितीय एकाच द्वित्वं कर्तव्यमस्ति। एकारं स्थापयतु ए, तदनन्तरम् अवशिष्टमस्ति धिषा। तत्र किं करोतु? धिष् इत्यस्य द्वित्वं करोतु। धिष् धिषा ए धिष् धिषा इति स्थितिः। तदनन्तरम् इदानीम् अभ्यास संज्ञा कस्य भवति वदतु? अभ्यासे पूर्वोऽभ्यास सूत्रेण अभ्यास संज्ञा, किन्तु अत्र प्रकृतस्थले अभ्यासे के वर्णाः सन्ति? धिष्। अभ्यासे के वर्ण? एकारः तु भिन्नः अस्ति, एकारः नास्ति अभ्यासे। एकारः पूर्वं पृथक्कृत्य अस्माभिः स्थापितः ए, तदनन्तरं वर्तते धिष्, तदनन्तरं वर्तते धिषा। धिष् इति वर्तते अभ्यासे। तत्र हलादिशेषः इति सूत्रेण अभ्यासस्य आदिर्हल् शिष्यते, अन्ये हल् लुप्यन्ते इति सूत्रेण अभ्यासस्य कस्य लोपः भवेत्? शकारस्य लोपः। तर्हि अभ्यासे कः अवशिष्टः सम्प्रति? धी। अभ्यासे धी इति अवशिष्टः। ए धी धिष इति स्थितिः। इदानीम् अभ्यासस्य एकं कार्यम् अवशिष्टं। धकारस्थाने दकारादेशकरणाय किं सूत्रं? न झलां जुषन्ति कथं? तत्र पदान्ते झलां जुषस्युः। अत्र पदान्तः वर्तते वा? अभ्यासस्तधी पदान्ते अस्ति। तर्हि अत्र दकारादेशकरणाय किं सूत्रं? तृतीय चतुर्थ
व्यञ्जनानां स्थाने तृतीयव्यञ्जनादेशविधानाय प्रथम-द्वितीयव्यञ्जनानां स्थाने प्रथमा-व्यञ्जनादेशविधानाय किं सूत्रं वर्तते? अभ्यासस्थ तृतीय-चतुर्थव्यञ्जनानां स्थाने तृतीयव्यञ्जनादेशः, अभ्यासस्थ द्वितीय-प्रथमव्यञ्जनानां स्थाने प्रथमव्यञ्जनादेशः केन सूत्रेण भवति? अभिषेक महोदय, भवान् जानाति? हाँ, भवान् अभ्यासे चर्च सूत्रम् उक्तवान् वा? अभ्यासे चर्च, अभ्यासे चर्च इति अनेन सूत्रेण किं भवति? धकारस्य स्थाने दकारादेशः भवति। अतः अभ्यासे वर्तते दि, कः वर्णः वर्तते अभ्यासे? दि। पश्यन्तु, इदानीं योजयतु। ए दि धिष, एदि धिष इति धातुर्वर्तते। अस्य धातुसंज्ञा वर्तते सनाद्यन्ता धातवः सूत्रेण शप् अग्रे आत्मनेपदं कर्तव्यं परस्मैपदं वा इति शङ्कायां सत्यां किं तस्य समाधानं? पूर्ववत् सनः इति प्रकृतं सूत्रमेव वदति। सन् प्रत्ययात् पूर्वः यः धातुः परस्मैपदी आत्मनेपदी वा तेनैव सदृशः सन्नन्तात् अपि आत्मनेपदं परस्मैपदं वा भवति। अयं धातु तु आत्मनेपदी आसीत् सन् प्रत्ययात् पूर्वम्, अतः सन्नन्तात् अस्मात् धातोः किं पदं भवति? आत्मनेपदम्। आत्मनेपदे पदे योजिते सति एदि धिषते इति रूपं सिद्धं भवति। एदि धिषते। अस्य विग्रहवाक्यं किम्? एदि धिषते। अतः पिपठिषति अस्य विग्रहवाक्यं वर्तते पठितुम् इच्छति। जिगमिषति विग्रहवाक्यं गन्तुम् इच्छति। जिघत्सति अत्तुम् इच्छति। चिकीर्षति कर्तुम् इच्छति। बुभूषति भोक्तुम् इच्छति। भवितुम् इच्छति, बुभुक्षति नहीं। तथैव एदि धिषते अस्य विग्रहवाक्यं किम्? एधितुम् इच्छति। एधितुम् इच्छति इत्युक्ते वर्धितुम् इच्छति, बढ़ना चाहता है कस्मिन्नपि क्षेत्रे वर्धितुम् इच्छति। मम प्रगतिर्भवेत्, अहम् अस्मिन् क्षेत्रे श्रेष्ठः भवामि इति कः इच्छति? सर्वे इच्छन्ति। स्वक्षेत्रे मम प्रगतिर्भवेत् इति सर्वे इच्छन्ति, किन्तु सर्वे प्रयत्नं कर्तुं नेच्छन्ति। प्रयत्नेन विना अहं महान् भवामि, प्रयत्नेन विना अहं विद्वान् भवामि, प्रयत्नेन विना अहं धनवान् भवामि, प्रयत्नेन विना अहं नेता भवामि इति वर्तते सर्वेषाम् इच्छा। इच्छया केवलं किमपि न भवति, पुरुषार्थः अपेक्षितः भवति। पुरुषार्थेन सर्वाणि कार्याणि सिद्धानि भवन्ति, न तु केवलम् इच्छया। तीव्रेच्छया भगवत्प्राप्तिर्भवितुं शक्नोति। भगवतः साक्षात्कारः भवेत् इति इच्छा। अन्येषां पदार्थानाम् इच्छा न भवेत्, केवलं भगवतः एव इच्छा, तर्हि तस्य प्राप्तिः भवेत्। किन्तु जगत् अन्तःपातिनः कस्यापि पदार्थस्य प्राप्तिः केवलम् इच्छया न भवति, पुरुषार्थेन भवति। अतः पुरुषार्थः कर्तव्यः। न वर्तते पुरुषार्थस्य महत्व विधायकम् एकं वचनम्, एकः श्लोकः। न हि सुप्तस्य सिंहस्य उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः। न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः इति। यः सुप्तः वर्तते तस्य मुखे मृगाः प्रविष्टाः न भवन्ति। पुरुषार्थः कर्तव्यः भवति, तदा एव सर्वं। यावन्तः महापुरुषाः सन्ति, यस्मिन् कस्मिंश्चित् क्षेत्रे विशिष्टाः जनाः वर्तन्ते, पुरुषार्थेनैव ते जाताः। क्रीडाक्षेत्रे भवतु वा धनक्षेत्रे भवतु, विद्वत्क्षेत्रे भवतु, विद्याक्षेत्रे भवतु, तदनन्तरं किं यथा भावक्षेत्रे येषां बह्वी ख्यातिर्वर्तते, एते बहु विशिष्टाः महापुरुषाः, ते अपि पुरुषार्थं कृतवन्तः। मम कथनस्य अभिप्रायः कः वर्तते? एदितुम् इच्छति, एदिशते। पुरुषार्थः अपेक्षितः भवति। सः अपि बहु समयपर्यन्तः कर्तव्यः भवति, निरन्तरतया कर्तव्यः भवति, आदरपूर्वकः कर्तव्यः भवति।
तदा एव साध्यं प्राप्तं भवति, अन्यथा न। अग्रिमं सूत्रं पश्यन्तु। हलन्ताच्च हलन्ताच्च हलन्तात् पञ्चमी विभक्ति एकवचनं च इति अव्ययम्। सूत्रात् अस्मिन् सूत्रे उपरिष्टात् कानिचन पदानि अनुवर्तन्ते। इको झल् इति सूत्रं कदाचन स्यात्, तस्मात् सूत्रात् इकः झल् अस्य अनुवृत्तिरागच्छति, सन् इति पदस्यापि अनुवृत्तिरागच्छति। अर्थः भवति इक् समीपात् हलः परः, इक् समीपः यः हल् वर्णः, तस्मात् हल् वर्णात् परः यः झलादि सन् प्रत्ययः सकिद् भवति। इक् समीपात् हलः परः झलादि सन् प्रत्ययः कित् स्यात् इति कित् अनेन विधीयते। वस्तुदृष्ट्या अस्य सूत्रस्य अत्र प्रयोजनं नासीत्। सन्नन्त प्रक्रियायामेव एतस्य उपयोगः, किन्तु दत्तम् एतदर्थं दत्तं यत् नि उपसर्गपूर्वकात् विष धातोः किं पदं भवति, परस्मैपदम् आत्मनेपदं वा? नि उपसर्गपूर्वकात् विष धातोः किं पदं भवति? आत्मनेपदं भवति, निर्विष इति सूत्रेण। तर्हि यदि भवतां जिज्ञासा भवेत् नि उपसर्गपूर्वकः विष धातुः आत्मनेपदी, तर्हि अस्मात् सन् प्रत्यययोजिते सत्यपि आत्मनेपदं भवेत्। तर्हि योजयितुम् इच्छामः वयं। नि उपसर्गपूर्वकात् विष धातोः सन् प्रत्यये कृते सति नि उपसर्गः अपरः एव स्थापनीयः, अनन्तरं तस्य योजना कर्तव्या। यथा रेल्यानस्य यद् इञ्जिनं वर्तते, तस्य मुख्यं यद्, तद् अनन्तरं तस्य योजना क्रियते। पूर्वं तु यत्र वयम् उपविशामः तानि यानि सन्दुकानि सन्ति, डिप्पे इति वयं वदामः, तस्यैव तत्र पट्टिकायां पूर्वं तेषाम् उपस्थितिः, तदनन्तरम् इञ्जनं पश्चात् आगच्छति। तथैव सन्दुकानि अपि तथैव न आगच्छन्ति, किन्तु यदि यानं तत्रैव वर्तते चेत् इञ्जिनं तत्र नास्ति। यदा समयः भवति तदनन्तरं तस्य योजना भवति, उपसर्गम् अनन्तरं योजनीयः। अतः पूर्वं वर्तते विष, तस्मात् सन् प्रत्यये कृते सति विष विष स द्वित्वं भवति न संज्ञौ सूत्रेण। हलादिशेषः विविश स, तदनन्तरं किं भवति? विविश स। अत्र धातु सेट् अस्ति अनेट् वा? विष धातु। कृश दंश दिश दृश मृष लिश रुष विष स्पृशो दश, दश शान्त धातुषु अनिट्कारिकायाम् अयं धातुः वर्तते न वा? अतः अस्मात् धातोः इडागमः न भवति पलादेः आर्धातुकप्रत्ययस्य। अतः स वर्तते विष विष स, हलादिः शेषे सति विविश स। तदनन्तरं व्रश्च भ्रज्य सृज मृज यज राज भ्राज छशां शः सूत्रेण विषधातोः तालव्यषकारस्य स्थाने मूर्धन्यषकारादेशः भवति, विविश स इति वर्तते। तदनन्तरं षडोः कः सि इति सूत्रेण सन् प्रत्ययस्य सकारस्य ककारादेशः भवति। षडोः कः षकारात् ढकारात् वा परस्य सकारस्य स्थाने ककारादेशः। ककारादेशे सति विविश न सकारस्य स्थाने ककारादेश न, षडोः षकार ढकारयोः स्थाने ककारादेशः सकारादि प्रत्यये परे सति। अतः ककारादेशः विषधातोः षकारस्य स्थाने भवति, सन् प्रत्ययस्य सकारस्य स्थाने वा? धातोः षकारस्य स्थाने भवति, षडोः षकारस्य स्थाने ककारादेश सकारादि प्रत्यये परे सति। अतः विविक् इति जातं। विविक् स आदेश प्रत्यययोः सूत्रेण सन् प्रत्ययस्य सकारस्य स्थाने मूर्धन्यषकारे जाते सति क्ष भवति, उभयं मिलित्वा
विविक्ष ये, नि उपसर्गः वर्तते ये, निविविक्ष इति जातं न वा? ये, तर्हि अत्र पुनः शङ्का उत्पन्ना भवति। सन् प्रत्यय परे सन् प्रत्यय आर् धातुक प्रत्यय अस्ति न वा? अस्ति तस्मिन् प्रत्यय परे सति पुगन्तलघुपधस्य च इति सूत्रेण उपधायः गुणः स्यात्। विविक्ष तत्र यः द्वितीयः इकारः वर्तते विविक् विविक्, तत्रत्यः इकारः ये, सः कीदृश वर्तते सन् प्रत्यय परे सति लघुपदः वर्तते। लघुपदं, सन् प्रत्ययस्य योजनायां सः तु गुरुर्भवति विक्ष तत्र संयुक्तवर्णः तत्र तदा जायते, किन्तु सन् प्रत्यय परे सति स्थितिर्वर्तते विविक्। सन् प्रत्यय परे सति विविक्, का स्थितिः? विविक्। ये, अग्रे अस्ति सन्, तस्मिन् काले तस्यां स्थितौ पुगन्तलघुपधस्य च इति सूत्रस्य प्राप्तिः प्रसक्तिः जाता न वा? जाता, तत्र गुणः स्यात्। तर्हि किमर्थं न भवति तत्र गुणः? किमस्ति तस्य उत्तरं? अजादि, किम् अजादि? यस्य सूत्रः अस्यैव हलन्ताच्च इति सूत्रमेव वदति। इक् समीपात् हलः परः झलादिः सन् विविक्। विविक् तत्र पश्यतु, विवि तत्र यः इकारः वर्तते तस्मात् समीपः हल् वर्तते क विविक् ककारः अस्ति। इक् समीपात् हलः ककारात् ककारः विविक् इत्यत्र इक् इत्युक्ते इकारः, तस्य समीपः हल् वर्णः कः? ककारः। तस्मात् परः झलादिः सन् अस्ति न वा? झलादिः सन् अत्र इडागमः न अभवत्, अतः सन् झलादिर्वर्तते। सः झलादिः सन् कीदृशः स्यात्? कित्वत् स्यात्, स कित् स्यात् इत्युक्ते अत्र सन् प्रत्यय कित् अभवत्। तर्हि कितम् आश्रित्य इग्लक्षणगुणवृद्धिर्भवति न भवति, इग्लक्षणगुणः वृद्धिर्वा न भवति, न भवति, अतः अत्र गुणः न जायते। तर्हि पश्यतु, धातुर्वर्तते निविविक्ष, अस्मात् परस्मैपदं कर्तव्यम् आत्मनेपदं वा? आत्मनेपदं, कथम् आत्मनेपदं कर्तव्यं? तस्मात् नैर्विष, नेर्विषः इति सूत्रेण सन् प्रत्ययस्य प्रकृतिः आत्मनेपदी वर्तते, अतः सन्नन्ततपि आत्मनेपदं भवति। निविविक्षते इति अनेन सूत्रेण केवलं सन् प्रत्ययस्य कित्वं विहितम् इति जातं। चलामः अग्रे। क्री धातोः आत्मनेपदविधानाय सूत्रमिदं वर्तते। गन्धनावक्षेपण सेवन साहसिक्य प्रतियत्न प्रकथनोपयोगेषु क्रियः। गन्धनावक्षेपण सेवन साहसिक्य प्रतियत्न प्रकथनोपयोगेषु क्रियाः। गन्धनावक्षेपण सेवन साहसिक्य प्रत्ययत्न प्रकथनोपयोगेषु इति सप्तमी विभक्तेः बहुवचनं, क्रियः इति पंचमी विभक्तेः एकवचनम्। एतेषु अर्थेषु गम्यमानेषु सत्सु यदि एतेषाम् अर्थानां बोधनं कर्तव्यं चेत् क्री धातोः आत्मनेपदं स्यात्। कति अर्थाः सन्ति? गन्धनं, अग्रे वर्तते अवक्षेपणं, सेवनं, साहसिक्यं, प्रतियत्नं, प्रकथनम्, उपयोगः, सप्त अर्थाः सन्ति। एतेषु सप्तसु अर्थेषु क्री धातोः आत्मनेपदं स्यात्। किन्तु गन्धनम् इत्युक्ते किम्? अवक्षेपणम् इत्युक्ते किम्? सेवनम् इत्युक्ते किम् इति तस्य व्याख्यानं टीकाकारेण क्रियते वृत्तिकारेण। गन्धनं, गन्धनं शब्दस्य अर्थः भवति सूचनं। सूचनं सूचनम् इत्युक्ते परदोषाविष्करणं, टिप्पण्यां लिखितम् अन्येषां दोषाणां प्रकटीकरणं भवति सूचनं। निन्दाकरणं सूचनं भवति। दोषाः सन्ति तस्य, किन्तु वयं वदामः। अन्येषां दोषाणां प्रकटीकरणं भवति सूचनम्। अयमपि अस्ति दोषः एव, न कर्तव्यः। किन्तु यदि दोषाः सन्ति वयं तेषां कथनं कुर्मः, अयं
एषः तु स्वल्पः अपराधः, किन्तु दोषाः न सन्ति, ततोपि वयं दोषारोपं कुर्मः, सः अपरः दोषः वर्तते। गुणेषु दोषाविष्कारः, सः कः दोषः, तस्य अपरः नाम वर्तते, किमपि अपरं नाम असूया। गुणेषु दोषाविष्कारः असूया, असूया दोषः। दोषेषु दोषाविष्करणम्, अन्येषां दोषेषु दोषाविष्करणं, दोषप्रकटीकरणं, सूचनम्, अयं भवति सूचनं। पैशून्यं, सूचपैशून्ये धातुर्वर्तते सूचनं। सूचनम् इत्युक्ते दोषाणां प्रकटीकरणम्। अयं प्रथमः अर्थः वर्तते। अस्य अर्थस्य बोधने सति, अस्य अर्थस्य बोधनं कर्तव्यं चेत् क्री धातोः आत्मनेपदं भवति। इत्युक्ते क्री धातोः अयमपि अर्थः वर्तते। उपसर्गः स्वस्य अर्थं न स्थापयति। धातुना सह यदि संयुक्तः भवति उपसर्गः, तर्हि किं स्वस्य अर्थेन सह मूल अर्थस्य परिवर्तनं करोति वा? न। सः किं करोति? तस्यैव धातोः अर्थस्य प्रकटीकरणं करोति, है न? धातोः अर्थः एव प्रकटीक्रियते उपसर्गेण, न तु अन्यत् किमपि कार्यम् इति। उद उपसर्गपूर्वकात् क्री धातोः अर्थः भवति गन्धनम्, इत्युक्ते परदोषाविष्करणम्। अस्मिन् अर्थे क्री धातोः आत्मनेपदं भवति, यथा उत्कुरुते इति। कस्य गणस्य अयं धातुः, क्री धातुः? जानन्ति भवन्तः? कस्य गणस्य? डुक्रीकरणे भुवादिगणस्य धातुः। कस्य गणस्य धातुः अयं? कुरुते। न्यूनातिन्यूनं विकरणं दृष्ट्वा तु धातूनां परिचयः भवेत्। आत्मनेपदमस्तु कुरुते। अत्र तनादिगणस्य अयं धातुः, तनादिक्रियभ्यः गुः भवति। तत्र उत्कुरुते अस्मात् धातु आत्मनेपदं। यद्यपि अयं धातुः उभयपदी वर्तते, क्री स्वरितञ्यित कर्तृभिप्राये क्रियाफले, किन्तु यदि गन्धन अर्थः गम्यमानः वर्तते चेत् क्री धातोः आत्मनेपदमेव भवति, न तु परस्मैपदम् इति नियमः अनेन क्रियते। ज्ञातम्? अस्मिन् अर्थे क्री धातोः आत्मनेपदम् एव स्यात्। क्रियायाः फलं कर्तारं प्राप्नुयात्, अन्यं वा प्राप्नुयात्। कर्तृगामिनी क्रियाफले धातुः आत्मनेपदं स्यात्, अन्यगामिनी क्रियाफले परस्मैपदं स्यात्। स्वरितञ्यित कर्तृभिप्राये कर्तारम् अनुगन्तुं शीलं यस्य क्रियाफलस्य। क्रियाफलं यदि कर्तारं प्राप्नोति तर्हि इत धातोः, यकार इत धातोः आत्मनेपदं भवति। किन्तु क्री धातुः यदि अस्य धातोः फलं कर्तारमपि प्राप्नुयात्, अन्यं वा प्राप्नुयात्, ततोपि किं पदं कर्तव्यम्? आत्मनेपदमेव कर्तव्यम् इति नियमः अनेन क्रियते। ज्ञातं? किं ज्ञातम्? क्री धातोः सर्वदा आत्मनेपदमेव कर्तव्यम् अस्मिन् अर्थे गम्यमाने सति इति अनेन नियमः कृतः। उत्कुरुते अस्य पदस्य कः अर्थः? सूचयति इत्यर्थः। सूचयति इत्युक्ते सूचपैशून्ये निन्दां करोति इति अर्थः भवति अस्य। गन्धनं, निन्दनं, परदोषप्रकटीकरणं करोति, सूचयति इत्यर्थः। अयं बहु विशालः दोषः वर्तते। अस्मासु सर्वेषु अस्य दोषस्य मार्जनं वस्तुदृष्ट्या कर्तव्यं। दोषाविष्कारेण, दोषप्रकटीकरणेन तस्य पापे वयमपि भागीदार होना। तस्य पापे वयमपि आश्रयिनः भवामः। इत्युक्ते तस्य पापे वयमपि आश्रयिनः भवामः। भवति पापस्य विभाजनं भवति तेन। यः कोऽपि व्यभिचारादिकं करोति, वयं वारं वारं तस्मिन् विषये किमपि वदामः चेत्
तस्य पापम् अस्मासु अपि आगच्छति शत सूचयति ज्ञातम् अग्रिमः अर्थः वर्तते अवक्षेपणम् अवक्षेपणम् अस्य अर्थः वर्तते भर्त्सनं भर्त्सनं तिरस्करणम् अयम् अर्थः भवति भर्त्सयति प्रताडयति तिरस्करोति इति अयम् अर्थः यदि गम्यमानः वर्तते चेदपि क्री धातुः आत्मनेपदं भवति यथा शेनो वर्तिकाम् उत्कुरुते शेनो वर्तिकाम् उत्कुरुते शेनः शेनः बाजपक्षी एक वर्तते पक्षी सः किं करोति वर्तिकाम् उत्करोति वर्तिका शब्दस्य अर्थः भवति चिडिया वर्तिका चटका चिडिया तं वर्तिकां सः किं करोति उत्करोति उत्कुरुते उत्कुरुते इत्युक्ते भर्त्सयति प्रताडयति चञ्च्वा तस्य भर्त्सनं करोति तं पीडयति अयम् अर्थः वर्तते अस्य ज्ञातं न वा पक्षिणः एव पक्षिणं खादन्ति पशवः एव पशून् खादन्ति इति तत्र परस्पराः सर्वे जनाः किं वर्तन्ते परस्परस्य मृत्युस्वरूपाः सन्ति इति तत्र उक्तं भागवते अपि सर्वे सर्वेषां मृत्युरूपाः शेनः वर्तिकाम् उत्कुरुते उत्कुरुते इत्युक्ते भर्त्सयति प्रताडयति पीडयति इति अयम् अर्थः भर्त्सयति इत्यर्थः भर्त्सनां करोति भवतः समीपं भवान् समीपः वर्तते तस्मिन्नेव समये अहं भवन्तम् अपशब्देन वदामि तदा सा निन्दा न भवति तद् वर्तते भर्त्सनं यदि पृष्ठे क्रियते दोषाणां प्राकट्यं सा भवति निन्दा किन्तु सम्मुखे क्रियते चेत् तद् भवति भर्त्सनं तस्य कृते सामर्थ्यम् अपेक्षते पृष्ठे पृष्ठे तु वयं नरेन्द्रमोदीवर्यमपि अपशब्दान् वदामः सर्वे वदन्ति न वा सामर्थ्यमस्ति सम्मुखे आगच्छति चेत् वदतु भर्त्सयति इत्यर्थः सर्वे सर्वान् पृष्ठे वदन्ति किन्तु सम्मुखे वक्तुं नास्ति सामर्थ्यं तृतीय अर्थः वर्तते सेवनं सेवनम् इत्युक्ते किं भवति सेवा सेवार्थः तु अस्ति एव सेवाकरणं तेषां यत् किमपि कार्यं वर्तते तस्य करणं हरिम् उपकुरुते हरिम् उपकुरुते इत्युक्ते सेवते हरेः सेवनं करोति पूजनं करोति मार्जनं करोति तत्र अन्यदन्यद् यत् किमपि वर्तते यथा माता बालकं सेवते माता बालकस्य यथा सेवां करोति तथैव अयं भक्तः हरिम् उपकुरुते सेवनं करोति सेवा सेवनम् इत्युक्ते सेवा अस्मिन् अर्थे अपि क्रियधातुः आत्मनेपदमेव भवति न तु परस्मैपदं सेवते इत्यर्थः उपकुरुते इत्यस्य अर्थः सेवते अयम् अर्थः वर्तते चतुर्थः अर्थः वर्तते साहसिक्यं किमर्थः वर्तते साहसिक्यं साहसिक्यं इत्युक्ते बलात्कारेण वशीकरणं बलात्कारेण बलं वर्तते बलसामर्थ्येन कश्चन न इच्छति ततोपि तस्य धनस्य अपहरणं कर्तव्यं वा तस्य चारित्र्यस्य अपहरणं कर्तव्यम् इति यथा नारी वर्तते अबला वर्तते तस्याः उपरि अत्याचारः बलम् अस्ति तदा एकः भवतु वा द्वित्राः जनाः मिलित्वा कस्याचित् नार्याः शीलम् अपहरन्ति तद्भवति साहसिक्यं परदारागमनम् अयं यद् वर्तते तद् उदाहरणं दीयते परदारान् प्रकुरुते प्रकुरुते इत्युक्ते तेषु सहसा प्रवर्तते तेषु साहसम् अपेक्षते तत्र दुस्साहसम् अस्मिन् जगति अपि तस्य बहु निन्दनं भवति तथैव नरके तु तस्य कृते विशिष्टा व्यवस्था वर्तते यतः तप्तः लोहस्य स्तम्भः वर्तते तत्र तप्तलोहस्तम्भः किं तत्र वयं वदामः तथा काष्ठानि वयं प्रज्वालयामः तदा तेषां खण्डाः न भवन्ति वा अंगारा इति शब्दः वर्तते संस्कृतभाषायामपि कोयला इति संस्कृतभाषायां हिन्दीभाषायां वयं वदामः ते यदि तप्ताः भवन्ति
रक्तवर्णाः वर्णीयाः दृश्यन्ते न वा, जी तादृशः एकः तप्तलोहस्तम्भः तत्र वर्तते। यः कोऽपि परदारागमनं करोति नरके, सः यः स्तम्भः वर्तते तं स्तम्भं बलात् आलिङ्गनं कारयति। स्त्री सदृशः स्तम्भः सः वर्तते, अग्नेः निर्मितः, तं बलात् तत्र एताम् आलिङ्गनं करोति इति कारयन्ति। शरीरं दग्धं भवति किन्तु बलात् ते तथैव कारयन्ति। ये परदारागमनं कुर्वन्ति शरीरं दग्धं भवति किन्तु वारं वारं, तस्मिन् काले कथं त्वं कृतवान् असि बलात्। अतः बहु तत्र धार्ष्ट्यम् अपेक्षते निषिद्धकर्मणि अपि, निषिद्धकर्मकरणाय। तेषु सहसा प्रवर्तते परदारान् प्रकुरुते इत्युक्ते तेषु सहसा प्रकुरुते। एतत् सम्प्रति काले अस्यापि विचारः कर्तव्यः। जनाः किं वदन्ति, इदानीं पर्यन्तं सा कस्यापि दारा न वर्तते। यस्याः विवाहः न जातः सा कस्याः दाराः वर्तन्ते, सा कस्यापि पत्नी न वर्तते, अतः तस्याः गमनं नास्ति दोषः इति वदिष्यन्ति। तथैव नास्ति, यत् सम्प्रति काले नास्ति वा तत् उन्मत्तता वर्तते। गर्ल् फ्रेण्ड् इति, फ्रेण्ड् इति शब्दस्य किं तथैव दुरुपयोगः क्रियते, सः अपि अस्ति महान् दोषः एव। यद्यपि तस्यापि इच्छा भवेत्, भवतापि इच्छा भवेत्, किन्तु सा भवतः न वर्तते। यावत् कालपर्यन्तं विवाहः न भवति तावत् कालपर्यन्तं सा भवतः पत्नी न वर्तते। अतः तस्याः दर्शनमपि व्यभिचारात्मकः दोषः एव भवति। तस्य कर्मणः फलमपि तादृशमेव। विवाहः यावत् पर्यन्तं न भवति तावत् पर्यन्तं तादृशेषु कर्मसु कदापि प्रवृत्तिर्न भवेत्। ब्रह्मचर्यस्य भङ्गः न कर्तव्यः। तेषु सहसा प्रवर्तते परदारान् प्रकुरुते। अस्य वाक्यस्य अयम् अर्थः वर्तते। बुद्धिः यावत् कालपर्यन्तं परिशुद्धा न भवति तावत् कालपर्यन्तं वयं कस्मिन्नपि क्षेत्रे सफला न भवामः। परदारागमनेन वा तथैव यद्वर्तते सम्प्रति ब्रह्मचर्यभङ्गेन अस्माकं बुद्धिः दूषिता भवति, कामादिविकाराणां प्राबल्यं तस्मिन् आगच्छति। तदनन्तरं वयं न व्यवहारक्षेत्रस्य उपयोगिनः तिष्ठामः, न तु आध्यात्मक्षेत्रस्य उपयोगिनः। कस्मिन्नपि क्षेत्रे अस्माकं गतिर्न भवति यदि ब्रह्मचर्यम् अस्माकं समाप्तं भवति चेत्। शरीरं विकृतं भवति व्यभिचारेण, मनः अपि दूषितं भवति। तर्हि एतदेव साधनद्वयं, शरीरस्य स्वस्थता मनसः स्वस्थता, उभयस्वस्थतयोः हानौ सत्याम् अस्माकं कस्मिन् क्षेत्रे प्रगतिर्भवेत्। तेषु सहसा प्रवर्तते परदारागमनेषु। सहसा इत्युक्ते बलात्कारेण, साहसेन, धार्ष्टेन तस्मिन् प्रवृत्तः भवति। ज्ञातमेतत्। तदनन्तरम् अर्थः वर्तते अग्रिमः, प्रतियत्नं, गन्धनम्, अवक्षेपणं, सेवनं, साहसिक्यं। पञ्चमः अर्थः वर्तते प्रतियत्नं। प्रतियत्नशब्दस्य कः अर्थः? प्रतियत्नशब्दस्य अर्थः भवति गुणाधानं। प्रतियत्नशब्दस्य अर्थः गुणाधानं, स्वस्य गुणस्य आधानकरणं भवति एव। वयं यदि अङ्गारान् हस्ते स्थापयामः, कृष्णाङ्गारान् कोयले यदि अस्माकं हस्ते वर्तन्ते तर्हि तेषां प्रक्षेपे सत्यपि हस्ते कृष्णिमा तिष्ठति न वा? कृष्णिमा आगच्छति। ज्ञातम् अहं किं वदामि? यदि अङ्गारान् वयं हस्ते स्थापयामः तदनन्तरं तेषां प्रक्षेपं कुर्मः, ततोपि हस्ते कृष्णिमा आगच्छति न वा? कालिमा आगच्छति। तथैव तद्भवति गुणाधानं, स्वस्य गुणस्य आधानं। कषायः वर्तते, तेन किं, तेन सह यदि वयं वस्त्राणि जले प्रक्षिपामः तर्हि अस्माकं वस्त्रं, श्वेतवस्त्रं कथं भवति? काषायं भवति। इत्युक्ते कषायः किं करोति? स्वस्य गुणस्य तस्मिन् वस्त्रे आधानं करोति इति।
अत्र गुणाधानस्य उदाहरणं दीयते। एधः दकस्य उपस्कुरुते, एधः दकस्य उपस्कुरुते। एधः इत्युक्ते भवति काष्ठं, काष्ठं किं करोति? जलस्य उपस्कुरुते इत्युक्ते जलस्य उपरि स्वस्य गुणान् आधत्ते, स्वस्य गुणानाम् आधानं करोति। दकस्य, दक यथा उदक शब्दः वर्तते तथैव अपरः दक शब्दोऽपि अस्ति। अत्र शङ्का तु भवद्भिः एव कर्तव्या, किन्तु भवन्तः न कुर्वन्ति, अतः अहमेव कृत्वा समादधामि यत् दकस्य इत्यत्र षष्ठी विभक्तिः किमर्थं योजिता? अत्र तु कर्म वर्तते। एधः दकम् उपस्कुरुते इति भवेत्। दकस्य इति षष्ठी विभक्तेः प्रयोगस्य किं प्रयोजनं, किं निमित्तम् इति शङ्कायाम् अस्य कृते एकं सूत्रं वर्तते अष्टाध्याय्यां। क्रियः प्रतियत्ने, क्रियः प्रतियत्ने, प्रतियत्ने अर्थे गम्यमाने सति क्रि धातोः कर्मणि षष्ठी विभक्तिर्भवति। क्रि धातोः कर्मणि षष्ठी विभक्तिर्भवति। अनेन सूत्रेण किं भवति? अत्र षष्ठी विभक्तिः। दकस्य द्वितीया विभक्तिर्भवेत्, किन्तु षष्ठी विभक्तिः गुणाधान अर्थगम्यमानः वर्तते तेन। अस्तु, वाक्यस्य अर्थः कः वर्तते? काष्ठं जलस्य उपरि स्वगुणान् आधत्ते। काष्ठं यथा वर्तते रक्तवर्णीयं श्वेतवर्णीयं यथा कथञ्चित् वर्ततां नाम, यदि जले वयं स्थापयामः तर्हि जले तस्य रङ्गः आगच्छति वा रूपम् आगच्छति, अथवा किम् आगच्छति? तत्र गन्धः, यथा काष्ठस्य गन्धः तथैव जलस्यापि गन्धः भवति, तदेव भवति गुणाधानं। ज्ञातं? गुणम् आधत्ते, स्वस्य गुणान् तत्र आधानं करोति, स्थापयति। षष्ठः अर्थः वर्तते प्रकथनं। प्रकथनम् इत्युक्ते प्रकर्षेण कथनं। कथाः प्रकुरुते, कथाः प्रकुरुते। सम्प्रति कुर्वन्ति न वा सर्वे? कर्तव्यः अपि कथाः, कथाः प्रकुरुते। कथाः इत्यत्र का विभक्तिः? बहुवचन, बहुवचनम्। एषा विभक्तिर्वर्तते वा? नहीं, प्रथमा बहुवचन। प्रथमा विभक्ते बहुवचनं। कर्ता कः वर्तते अत्र? द्वितीया विभक्ति बहुवचनं। द्वितीया विभक्तेः बहुवचनं। कथाः, कथा कथे, कथाः कथां कथे, कथाः कथाः प्रकुरुते। प्रकुरुते अत्र धातोः कः अर्थः? प्रकथनं। कः अर्थः वर्तते? प्रकर्षेण कथनं। प्रकुरुते इत्युक्ते प्रकथयति इत्यर्थः। प्रकर्षेण कथयति, कथां कथयति। भगवतः कथा श्रोतव्यः, मन्तव्यः, निधिध्यासितव्यः। तदेव किं तत्र वर्तते भागवते अपि शुकदेव भगवता परीक्षित महाराजस्य प्रश्ने सति तदेव उत्तरं दत्तं। तत्र भगवतः गुणानां कीर्तनं कर्तव्यं, तथैव स्मरणं कर्तव्यं, कथनं च कर्तव्यं। यदि श्रोतारः आगच्छन्ति तर्हि कथनं कर्तव्यं, यदि वक्ता आगच्छति चेत् श्रवणं कर्तव्यं, न वक्ता वर्तते न श्रोता वर्तते तर्हि स्मरणं कर्तव्यं। श्रोतव्यः, स्मर्तव्यकीर्तितव्यश्च सदा हरिः किमपि वर्तते तत्र प्रकथयति इत्यर्थः। ज्ञातमेतत्? अग्रे अन्तिमः अर्थः वर्तते उपयोगः। उपयोगशब्दस्य कः अर्थः? उपयोगशब्दस्य अर्थः भवति धर्मादिकार्यार्थं द्रव्यस्य विनियोगः। मम समीपं वर्तते यद्धनं तद्धनम् अहं सम्यक् कार्ये तस्य उपयोगं कुर्मः, ब्राह्मणाय यच्छामः वा अन्यत् किमपि कार्यं कुर्मः तर्हि स भवति धर्मार्थविनियोगः इति। शतं प्रकुरुते उदाहरणं वर्तते। शतं प्रकुरुते, शतं प्रकुरुते इत्युक्ते धर्मार्थं विनियुङ्क्ते। शतरूप्यकाणि धर्मार्थं तस्य उपयोगं करोति, ददाति, यच्छति। कुत्र गोशाला वर्तते, महापुरुषाः कुत्रचित् तिष्ठन्ति, तत्र सेवा भवति, तत्र शतरूप्यकाणि यच्छति, भवति तद् धर्मार्थविनियोगः। वस्तुदृष्ट्या भण्डाराकरणम् इति तु नास्ति एव धर्मार्थविनियोगः। अस्तु, तथैव बहिष्ठ बाह्यदृष्ट्या जनाः चिन्तयन्ति
अत्रत्याः महापुरुषाः सन्ति, तेभ्यः वयं यदि धनादिकं यच्छामः चेत् अस्माकं कल्याणं भवेत् इति तेषां चिन्तनं वर्तते। किन्तु यस्य आवश्यकता वर्तते तस्मै दानेनैव भवति पुण्यं। येषाम् आवश्यकता न वर्तते तस्मै दानेन किमपि पुण्यं न भवति। भोजनं न वर्तते वा एतेषां? ये वर्तन्ते अत्रत्याः महात्मानः साधवः वा, दशसु स्थानेषु गत्वा दक्षिणामेव अर्जयन्ति, असु धर्मार्थं विनियुङ्क्ते, धर्मकार्यार्थं तस्य विनियोगं कुर्वन्ति। अहं तु चिन्तयामि विद्यार्थिनां कृते सर्वथा अस्य निर्बन्ध एव कर्तव्यः, इत्युक्ते किं, तस्य निषेध एव। ब्रह्मभोजे विद्यार्थिनां प्रवेशः न स्यात्। तेषां कृते यद् आवश्यकं तद्यदि प्राप्तं न भवति तर्हि पूरयतु तत्, किन्तु दक्षिणा इत्यादिकं तेषां कृते न स्यात्, एषा व्यवस्था। एते एव वर्तन्ते यैः किं तत्र नरकगमनाय सुनिश्चयः कृतः, तेषां कृते भवतु नाम भण्डार। विद्यार्थिनां कृते तेन किं भवति, पठनपाठनं हित्वा ते तत्रैव प्रवृत्ता भवन्ति। भवतु नाम केचन आगच्छन्ति अपि पाठे, किन्तु अधिकखादनेन बहु दूरगमनेन श्रमः भवति, तदा पाठे मनः न रमते, तत्र बुद्धिः अपि अशुद्धा भवति। अतः विद्यार्थिनां कृते, छात्राणां कृते सर्वथा अस्य निषेधः एव भवेत्। धर्मार्थं विनियुङ्क्ते, अस्य कृते, अस्य विषये अस्माकं विचारः, धर्मकार्याय तस्य विनियोगं करोति। अत्र सूत्रे एषु अर्थेषु एव क्री धातु आत्मनेपदम् इति किमर्थम् उक्तम्? एषु किम्? एषु सप्तसु अर्थेषु एव क्री धातु आत्मनेपदम्, अस्य किं प्रयोजनम् इति उच्यते। यदि एतेभ्यः अर्थेभ्यः अपेक्षया भिन्नः अर्थः यदि भवेत् क्री धातोः, तदा क्री धातोः आत्मनेपदं न भवति। यथा कटं करोति, तत्र न भवति आत्मनेपदम्। अन्तिमं सूत्रं वर्तते, एतत् सूत्रमपि पूर्वगतं, पुनः प्रसङ्गेन अत्र दत्तमस्ति। भुजो नवने, भुजः पञ्चमी विभक्ते एकवचनम्, अनवने सप्तमी विभक्तेः एकवचनम्, अवनम् इत्युक्ते रक्षणं, नावनमिति अनवनं, तस्मिन् भुजधातोः अर्थद्वयं वर्तते। भुजपालन अभ्यवहारयोः, पालनम् अभ्यवहारः इत्युक्ते भोजनं, भक्षणम्। अवन भिन्ने अर्थे इत्युक्ते भक्षणार्थे, अर्थद्वयं न वा, भोजनं भक्षणं पालनं च। तर्हि पालन भिन्नः कः अर्थः? भुजधातोः अर्थद्वयं, पालनं भक्षणं। तर्हि पालन भिन्नः कः अर्थः? भक्षणं। तस्मिन् अर्थे भुजधातु आत्मनेपदं स्यात्। अवन भिन्ने अर्थे, रक्षण भिन्ने अर्थे, अर्थात भक्षण अर्थे भुजधातुः आत्मनेपदम्। यथा ओदनं भुङ्क्ते, अयं धातुः कस्य गणस्य वर्तते? भुजधातुः। भुङ्क्ते, भुञ्जाते, भुञ्जते, कस्य गणस्य? भवन्तः जानन्ति वा कोऽपि कस्य गणस्य अयं धातुः? आदादिगणस्य नास्ति, रुधादिगणस्य अयं धातुः वर्तते। भुज रुधादिभ्यष्टं सूत्रेण ष्टं भवति मध्ये, तदनन्तरम् अग्रे त प्रत्ययः वर्तते। तत्र नकारस्य उपधा भूते अकारतस्य लोपः भवति। रुधादिभ्यष्टं, तदनन्तरं रुणद्धि रुन्धः, तत्र तिष्ठतु ईषत्, श्नसोरल्लोपः, श्नं प्रत्ययस्य अकारस्य लोपः भवति। कितिङ्गिति प्रत्यये परे सति, तथा च नकारस्य नष्टापदान्तस्य झलि अनुस्वारस्य यै परस्सवर्णः, सूत्रेण परस्सवर्णे सति ङकारः भवति। भुङ्क्ते, जकारस्य चोः कुः सूत्रेण कुत्वम्, ओदनं भुङ्क्ते, ओदनं खादति। अनवने किं? रक्षण भिन्ने अर्थे इति पदम्, इति पदस्य किं प्रयोजनम् इति शङ्कायां तत्र समाधानं महिं भुनक्ति, महीं
जानन्ति महीम् इत्यस्य पृथ्वीं। शब्दस्य पृथ्वीं भुनक्ति भुनक्ति इत्युक्ते पालयति पालयति। अयमर्थः भवति अस्मिन् अर्थे न भवति अस्मात् आत्मनेपदम् इति आत्मनेपदप्रक्रिया समाप्ता वस्तुदृष्ट्या 10 निमेषाणां कार्यम् अग्रिमप्रक्रियायाः किन्तु अत्रैव वयं तिष्ठामः 5-6 सूत्राणि एव सन्ति लघूनि सूत्राणि चालयामः श्वः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः शान्तिः शान्तिः